ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सदुष्प्रापयशाः प्रापदाश्रमं श्रान्तवाहनः। सदुष्प्रापयशाः प्रापदाश्रमं श्रान्तवाहनः। सदुष्प्रापयशाः प्रापदाश्रमं श्रान्तवाहनः। सायं संयमिनस्तस्य महिषी सखः। सायं संयमिनस्तस्य महर्षेर्महिषी सखः। सायं संयमिनस्तस्य महर्षेर्महिषी सखः। सः दुष्प्रापयशाः प्रापत् आश्रमं श्रान्तवाहनः। सायं संयमिनः तस्य महर्षेः महिषी सखः। प्रापत् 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 नाम प्राप्तवान्। कं प्रापत् कः कः आदौ सः प्रापत् सः कथं भूतः श्रान्तवाहनः सः प्रापत् कं प्रापत् सः आश्रमं प्रापत् सः कथं भूतः इतोपि दुष्प्रापयशाः सः आश्रमं दुष्प्रापयशाः संयमिनः सः दुष्प्रापयशाः श्रान्तवाहनः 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 इतोपि महिषी सखः महिषी सखः आश्रमं दुष्प्रापयशाः श्रान्तवाहनं महिषी सखः सः आश्रमं प्रापत्। कस्य महर्षेः इतोपि तस्य संयमिनः सायं कस्मिन् समये सायं प्रापत् सायं so சேர்ந்து சொன்னா எப்படி இருக்கும் दुष्प्रापयशाः श्रान्तवाहनः महिषी सखः सः संयमिनः तस्य महर्षेः सायम् आश्रमं प्रापत्। तर्हि दुष्प्रापयशा सः नाम कः दिलीपः किं
सः आश्रमं प्रापत् कस्य तस्य वसिष्ठस्य आश्रमं प्राप्तवान् दुष्प्रापयशाः सः कथमासीत् दुष्प्रापयशाः दुष्प्रापयशाः नाम यशः नाम कीर्तिः तर्हि कीर्तिः तस्य कथमासीत् इत्युक्तौ दुष्प्रापं दुःखेन प्राप्तुं शक्यं नाम अत्यन्तं दुर्लभम् इत्यर्थः नाम सुलभं नास्ति तादृशं यशः प्राप्तुं अतः सः तादृशः दुष्प्रापयशाः श्रान्तवाहनः बहु दूरादागतः खलु सः अतः श्रान्तवाहनः वाहनशब्देन प्रकृतम् इदं स्वीक्रियते अश्वादिकं यस्य सः नाम अश्वादि यत् वाहनमासीत् तत्सर्वं श्रान्तं तादृशः सः आसीत् सोऽपि श्रान्तः तद्वशात् अनन्तरं महिषी सखः महिषी नाम राज पत्नी महिषी इत्युच्यते राजपत्नी यतः राज्ञः बह्व्यः पत्न्यः भवितुमर्हन्ति पत्न्यः तासु पत्नीषु या धर्मपत्नी न केवलं धर्मपत्नी परं राणी इति च उच्यते so you have something called as officiating as the queen. There may be many wives to a king, but there can only be one queen. She is called as Mahishi. प्रकृते सा सुदक्षिणा सुदक्षिणा इति महिषी तया सखः नाम सा एव सखी सखा अथवा नाम अयम् एकाकी नासीत् तया सह आगतः इत्यभिप्रायः संयमिनः तस्य महर्षेः तस्य नाम वसिष्ठस्य सः कथमासीत् संयमी संयमः नाम किम् इन्द्रियनिग्रहः अथवा व्रतादिकं यस्य यत् भवति तत्सर्वं संयमनं संयमी नाम नियमः इत्यप्यर्थः संयमशब्दस्य तर्हि नियमविशिष्टस्य अथवा जितेन्द्रियस्य महर्षेः तस्य वसिष्ठस्य आश्रमं सायं सायंकाले प्राप्तवान् दिलीपः புரியல என்னன்னா दुष्प्रापयशाः वा दुष्प्रापयशाः दुष्प्रापयशाः नाम he has got lot of kirti but with that kind of a kirti is not easy to achieve. Dushprapa means what? Prapaha praptihi nama so to beget, right? Dushprapti nama dukkhena. It's not easy to achieve that kind of a fame. Yashaha is not only fame but even something like that. Okay. Okay. सः दकारान्त पुंलिंग तच्छब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं दुष्प्रापयशाः सकारान्त नपुंसकलिंग दुष्प्रापयश शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं प्रापत् प्रापत् is प्र इत्युपसर्गपूर्वक आप्लुगतौ आप्लुगतौ इति धातोः लङ् लुङ् भूते लुङ् आपत् आप्ताम् आपुः तथा आगच्छति प्रथमपुरुषे एकवचनान्तं रूपम् आश्रमम् अकारान्त नपुंसकलिंग आश्रम शब्दस्य पुल्लिङ्गः आश्रमः अकारान्त पुंलिंग आश्रम शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपं श्रान्तवाहनः अकारान्त पुंलिंग श्रान्तवाहन शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं सायं
सायम् is द्वितीय क्रिया विशेषणम here. Okay. It's add. So क्रिया विशेषणानां कर्मत्वं क्लीबता च. So नपुंसकलिंग द्वितीय विभक्ति एकवचनान्त. नपुंसकलिंग द्वितीय विभक्ति एकवचनान्त. संयमिनः नकारान्त पुंलिंग संयमिन शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं तस्य दकारान्त पुंलिंग तच्छब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं महर्षेः इकारान्त पुंलिंग महर्षि शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं महिषी सखः अकारान्त पुंलिंग महिषी सख शब्दस्य प्रथमा विभक्ति एकवचनान्तं. दुष्प्राप यशाः दुष्प्रापं यशः यस्य सः दुष्प्राप यशाः. ओके. बहुव्रीहि. श्रान्तवाहनः श्रान्तः वाहनः यस्य सः श्रान्तवाहनः अथवा श्रान्तं वाहनं यस्य सः श्रान्तवाहनः. देन् संयमनस्तस्य महिषी सखः महिष्याः सखा महिषी सखः. महिष्याः सखा महिषी सखा. सखा सख्या सखी शब्दः वस्तुगत्या किम् इकारान्त शब्दः. सखा सखायु सखायः. So it's a विशेष शब्द. But when there is a samasa, it becomes akaranta shabda. Okay. Once recite the shloka. सदुष्प्रापयशाः प्रापदाश्रमं श्रान्तवाहनः सायं संयमिनस्तस्य महर्षेर्महिषी सखः. अत्रैव स्थापयामः अद्य.